सर्वत्र गोविन्दनामसंकीर्तनं गोविन्दा गोविन्दा दशकम् मध्योद्भवे मद्योद्भवे भुवैलावृतनां निवर्षे गौरीप्रदानवनिता जनमात्रबाजी शर्वेण मन्त्रनुदिबे सङ्कर्षणात् मगमधीश्वर संश्रये त्वाम् भद्राश्वनामकैलावृतपूर्ववर्षे भद्रश्रवो भेर् ऋषिभिः परिणूयमानं कल्पान्तकूडनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तं ध्यायामि दक्षिणगदे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिशेव्यमाणम् उत्तुङ्गशान्त तवलाकृतिमेघसुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तं वर्षे प्रतीसि ललितात्मनिकु तुमाले लीला ललिता लक्ष्म्या प्रजापदि निषेव्यमानं तस्याप्रियाय दृतकामत्तनुं भजे त्वां रम्येऽप्युदीचि खलु रम्यक नाम्नि वर्षे तद्वर्षनाथ मनुवर्यसवर्यमानं भक्तैकवत्सलमत्सर हृदत् मत्स्याकृतिं मत्स्याकृतिम्बुवननाथ भजे भवन्तम् वर्षेहिरन्मयसमाह्वयम् औत्तराहम् आसीनमद्रिधृतिकर्मटकामठाङ्गं संसेवते पितृगणप्रवरोऽ्यमायं तं त्वां भजामि भगवन् परचिन्मयात्मन् किं चोत्तरेषु कुरुषु प्रिययादरण्या संसेवितो महितमन्त्रनुदि तं श्राक्रकृष्टकणपृष्टकरिष्टवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाक्यवर्षे संसेवितो हनुमता तृडभक्तिवाजा सीताभिरामपरमाद्बुतरूपशाली रामात्मकः परिपाहि विष्णो श्रीनारदेन सह भारतकण्ठमुख्यै त्वं साङ्ख्ययोगनुतिभेः समुपास्यमानः आकल्पकालमिघ साधुजनाभिरक्षी नारायणो नरसख परिपाहि भूमन् द्वीपे भजन्ति कुशनामनिवह्निरूपं क्रौञ्चेम्बुरूपमत वायुमयं च साके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैत्रिवादिबिरुडुप्रकरैः क्रहैश्च पुच्छादिकेष्वयवेष्वविकल्प्यमानैः त्वं शिंसुमारबपुषामहतामुपास्यः सन्ध्यासुरुन्दिनरकं मम सिन्धुसायिन् <laughs> पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्वशीर्षं नीलाम्बरं द्रुतहलं भुजकाङ्गनाभिर्जुष्टं भजे हरकदान् गुरुकेखनाथ very